ओम श्री गणेशाय नमः। अथ श्री महाकाल शनि मृत्युंजय स्तोत्रम्। अथ ध्यानम्। नीलाद्रिशोभाञ्चित दिव्यमूर्तिः खड्गी त्रिदण्डी शरचापहस्तः शम्भुर्महाकाल शनिः पुरारिः जयत्यशेषासुरनाशकारी विनियोगः। ओम अस्य श्री महाकाल शनि मृत्युंजय स्तोत्र मंत्रस्य पिप्पलादिर्षिरनुष्टुप् छन्दो महाकाल शनिर्देवता शं बीजमायसो शक्तिः कालपुरुषायेति कीलकम् ममा कालापमृत्युनिवारणार्थे पाठे विनियोगः। ओम महाकाल शनि मृत्युंजयाय नमः। नीलाद्रिशोभाञ्चित दिव्यमूर्तिः खड्गोत्रिदण्डे शरचापहस्तः शम्भुर्महाकाल शनिः पुरारिः जयत्यशेषासुरनाशकारी मेरुपृष्ठे समासीनं सामरस्ये स्थितं शिवं प्रणम्य शिरसा गौरी पृच्छति स्म जगद्दितां पार्वत्युवाच भगवन् देवदेवेश भक्तानुग्रहकारकम् अल्पमृत्यो विनाशाय यत्त्वया पूर्वसूचितं तदेव त्वं महाबाहो लोकानां हितकारकम् तव मूर्ति प्रभेदस्य महाकालस्य साम्प्रतं शनेर्मृत्युञ्जय स्तोत्रम् ब्रूहि मे नेत्रजन्मनः अकाल मृत्युहरणम् अपमृत्यु निवारणम् शनि मंत्र प्रभेदाये तैर्युक्तं यत्स्तवं शुभं प्रतिनाम चतुर्यन्तं नमोन्तं मनुनायुतं। श्रीशंकर उवाच नित्ये प्रियतमे गौरी सर्वलोकहिते रते गुह्याद्गुह्यतमं दिव्यं सर्वलोकोपकारकं शनिमृत्युञ्जय स्तोत्रं प्रवक्ष्यामि तवाधुना सर्वमङ्गलमाङ्गल्यं सर्वशत्रुविमर्दनं सर्वरोगप्रशमनं सर्वापद्विनिवारणं शरीरारोग्यकरणं आयुर्वृद्धिकरं नृणां यदि भक्तासि मे गौरी गोपनीयं प्रयत्नतः गोपितं सर्वयतन्त्रेषु तच्छृणुस्व महेश्वरी ऋषिन्यासं करन्यासं देहन्यासं समाचरेत् महोग्रं मूर्ध्नि विन्यस्य मुखे वैवस्वतं न्यसेत् गले तु विन्यसेन् मन्दं बाह्वोर्मह अग्रं न्यसेत् हृदि न्यसेन्महाकालं गुह्ये कृशतनुं न्यसेत् जान्वों तोडुचरं न्यस्य पादयोस्तु शनैश्चरम् एवं न्यासविधि कृत्वा पश्चात् कालात्मनः शनेः न्यासं ध्यानं प्रवक्ष्यामि तनौ शार्वा पठेन्नरः कल्पादियुगभेदाश्च कराङ्गन्यासरूपिणः कालात्मनो न्यसेद्गात्रे मृत्युञ्जय नमोऽस्तु ते मन्वन्तराणि सर्वाणि महाकालस्वरूपिणः भावयेत् प्रतिप्रत्यङ्गे महाकालाय ते नमः भावयेत् प्रभवाद्यब्दान् शीर्षे कालजिते नमः नमस्ते नित्यसेव्याय विन्यसेदयने ब्रुवो सौरगे च नमस्तेस्तु गण्डयोर्विन्यसेत्तदून् श्रावणं भागेत् दक्षिणोर्नमः कृष्णनिभाय च महोग्राय नमो भाद्रं तथा श्रवणयोर्न्यसेत् नमो वै दुर्निरीक्ष्याय चाश्विनं विन्यसेन्मुखे नमो नीलमयूखाय ग्रीवायां कार्तिकं न्यसेत् मार्गशीर्षन्यसेद् बाह्वोर्महारौद्राय ते नमः ऊर्ध्वलोकनिवासाय पौषं तु हृदये न्यसेत् नमः कालप्रबोधाय माघं वै चोदरे न्यसेत् मन्दगाय नमो मेढे न्यसेद्वार्फाल्गुनं तथा ऊर्वोन्यसेच्चैत्रमासं नमः शिवोऽश्वभावश्च वैशाखं विन्यसेन्ज्वान्वोर्नमः संवर्तकाय च जङ्घयोर्भावये ज्येष्ठं भैरवाय नमस्तथा आषाढं पाद्योश्चैव शनगे च नमस्तथा कृष्णपक्षं च क्रूराय
नमः आपादमस्तके न्यसेदाशीर्षपादान्ते शुक्लपक्षं ग्रहाय च नयसेन्मूलं पादयोश्च ग्रहाय शनगे नमः नमः सर्वजिते चैव तोयं सर्वाङ्गुलौ न्यसेत् न्यसेद्गुल्फद्वगे विश्वं नमः शुष्कतराय च विष्णुभं भावगे जङ्घो भगे शिष्टतमायते जानोद्वये धनिष्ठां च न्यसेत् कृष्णरुचे नमः ऊरोद्वये वरुणार्न्यसेत् कालभृते नमः पूर्वभाद्रं न्यसेन्मेढे जटाजूटधराय च पृष्ठ उत्तरभाद्रं च करालाय नमस्तथा रेवतीं च न्यसेन्नाभो नमो मन्दचराय च गर्भदेशे न्यसेद्दस्त्रं नमः श्यामतराय च नमो भोगिस्त्रजे नित्यं यमं स्तनयुगे न्यसेत्कृत्तिकां हृदये नमस्तौलप्रियाय च रोहिणीं भावगे धस्ते नमस्ते खड्गधारिणे मृगम्ने सद्वामहस्ते त्रिदण्डोल्लसिताय च कक्षोर्ध्वभावगे द्रौद्रं नमो वै बाणधारिणे पुनर्वसो मूर्धौ नमो वै चापधारिणे तिष्यं न्यसेद्दक्षबाहौ नमस्ते हरमन्यवे सार्पं न्यसेद्वामबाहौ चोग्रचापायते नमः मघां विभावयेत् कण्ठे नमस्ते भस्मधारिणे मुखे न्यसेद्भगश्च नमः क्रूरग्रहाय च भावयेद्दक्षिणासायाम् अर्यमाणश्च योगिने भावयेद्वामनासायां हस्तर्क्ष्यं धारिणे नमः त्वाष्ट्रं न्यसेद्दक्षकर्णे कृसन्रान्न प्रियायते स्वातिं न्यसेद्वामकर्णे नमो ब्रह्ममयायते विशाखां च दक्षनेत्रे नमस्ते ज्ञानदृष्टये मैत्रं न्यसेद्वामनेत्रे नमोऽन्धलोचनायते शाक्रं न्यसेच्च शिरसि नमः संवर्तकाय च विष्कुम्भं भावयेच्छीर्षे सन्धौ कालायते नमः प्रीतियोगं भ्रुवोः सन्धौ महामन्दं नमोऽस्तु ते नेत्रयोः सन्धा वायुस्मद्योगं भीष्मायते नमः सौभाग्यं भावयेन्नासा सन्धौ फलाशनाय च शोभनं भावयेत् कर्णे सन्धौ पिण्यात्मने नमः नमः कृष्णयातिगण्डं हनुसन्धौ विभावयेत् नमो निर्मांसदेहाय सुकर्माणं शिरोधरे धृतिं न्यसेद्दक्षबाहौ पृष्ठे छायासुताय च तन्मूलसन्धौ शूलं च न्यसेदुग्रायते नमः तत्कूर्परे न्यसेद्गण्डे नित्यानन्दायते नमः वृद्धिं तन्मणिवन्दे च कालज्ञाय नमो न्यसेत् ध्रुवं तदङ्गुलीमूलसन्धौ कृष्णायते नमः व्याघातं भावयेद्वाम बाहुपृष्ठे कृशाय च हर्षणं तन्मूलसन्धौ भूतसन्तापिने नमः तत्कूर्परे न्यसेद्वज्रं सानन्दाय नमोऽस्तु ते सिद्धिं तन्मणिबन्धे च न्यसेत्कालाग्नये नमः व्यतिपातं काराग्रेषु न्यसेत्कालकृते नमः वरीयांसं दक्षपार्श्व सन्धौ कालात्मने नमः परिघं भावयेद्वाम पार्श्वसन्धौ नमोऽस्तु ते न्यसेदक्षोद्रुसन्धौ च शिवं वैकालसाक्षिणे तज्जानं भावयेत् सिद्धिं महादेहायते नमः साध्यं न्यसेच्च तद्गुल्फ सन्धौ घोरायते नमः न्यसेत्तदङ्गुलीसन्धौ शुभं रौद्रायते नमः न्यसेद्वामारुसन्धौ च शुक्लकालविदे नमः ब्रह्मयोगं च तज्जानो न्यसेत्तद्योगिने नमः ऐन्द्रं तद्गुल्फसन्धौ च योगाधीशायते नमः न्यसेत्तदङ्गुलीसन्धौ नमो भव्याय वैद्रिति चर्मणि भवकर्णं भावयेद्दजने नमः बालवं भावयेद्रक्ते संहारक नमोऽस्तु ते कौलवं भावयेद्रस्नि नमस्ते सर्वभक्षिणे तैत्तिलं भावये नमसि आसमान् सप्रियायते गरं न्यसेद्वपायां च सर्वग्रासायते नमः न्यसेद्वणिजं मज्जायां सर्वान्तक नमोऽस्तु ते वीर्ये विभावये द्विष्टिं
नमोऽन्यमन्युग्रतेजसे रुद्रमित्र पितृवसु वारिण्येताश्च पञ्च च मुहूर्ताश्च दक्षपाद नखेषु भावये नमः खगेशाय च खस्थाय खेचराय स्वरूपिणे पुरुहूत शतमखे विश्ववेधो विधुस्तथा मुहूर्ताश्च वामपाद नखेषु भावये नमः सत्यव्रताय सत्याय नित्यसत्याय ते नमः सिद्धेश्वर नमस्तुभ्यं योगेश्वर नमोऽस्तु ते वह्निनक्तं चरश्चैव वरुणार्य मनोयनकान् मुहूर्ताश्च दक्षहस्त नखेषु भावये नमः लग्नोदयाय दीर्घाय मार्गिणे दक्षदृष्टये वक्राय चातिक्रूराय नमस्ते वामदृष्टये वामहस्तनखेष्वन्त्य वर्णेशाय नमोऽस्तु ते गिरिशार्णी बुध्न्यपूषाज पस्पद्रश्चाश्च भावयेत् राशिभोक्त्रे राशिगाय राशिभ्रमणकारिणे राशिनाथाय राशीनां फलदात्रे नमोऽस्तु ते चियमाग्नि चान्द्रिदितिवज विधातृश्च विभावयेत् ऊर्ध्वहस्त दक्षनखेस् त्वत्यकालाय ते नमः तुलोच्चस्थाय सौम्याय नक्रकुम्भग्रहाय च समीरत्वस्तजीवाश्च विष्णुतिग्मधृतिन्यसेत् ऊर्ध्ववामहस्तनखे शून्यग्रहनिवारिणे तुष्टाय च वरिष्ठाय नमो राहुसखाय च रविवारं ललाटे च न्यसेत् भीमदृशे नमः सोमवारं न्यसेदास्ये नमो मृतप्रियाय च भामवारं न्यसेत्वास्ते नमो ब्रह्मस्वरूपिणे मेढ्रं न्यसेत् सोमवारं नमो जीवस्वरूपिणे वृषणे गुरुवारं च नमो मन्त्रस्वरूपिणे भृगुवारं मलद्वारे नमः प्रलयकारिणे पादयोः शनिवारं च निर्मांसाय नमोऽस्तु ते घटिका न्यसेत् केशेषु नमस्ते सूक्ष्मरूपिणे कालरूपिन्नमस्तेस्तु सर्वपापप्रणाशकः त्रिपुरस्य वदार्थाय शम्भुजाताय ते नमः नमः कालशरीराय कालानून्नाय ते नमः कालहेतो नमस्तुभ्यं कालनन्दाय वै नमः अखण्डदण्डमानाय त्वनाद्यन्ताय वै नमः कालदेवाय कालाय कालकालाय ते नमः निमेषादि महाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं दातारं सर्वभव्यानां भक्तानामभयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं अकालमृत्युहरणमपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कालरूपेण संसार भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं दुर्निरीक्ष्य स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कालस्य वशगाः सर्वे न कालः कस्यचिद्वशः तस्मात् त्वां कालपुरुषं प्रणतोऽस्मि शनैश्चरं कालदेव जगत्सर्वं काल एव विलीयते कालरूपं स्वयं शम्भुः कालात्मा ग्रहदेवतां चण्डीशो रुद्रडाकिन्याक्रान्तं चण्डीश उच्यते विद्युदाक्कलितो नद्यां समारूढो रसाधिपः चण्डीश शुकसंयुक्तो जिह्वया ललितः पुनः शतजास्तमसि शोभि स्थिरात्मा विद्युतायुतः नमोऽन्तो मनुरित्येष शनितुष्टिकरः शिवे आद्यन्तेष्टोत्तरशतं मनुमेनं जपेन्नरः यः पठे शृणुयाद्वापि ध्यात्वा सम्पूज्य भक्तितः तस्य मृत्योर्भयं नैव शतवर्षावधिप्रिये ज्वराः सर्वे विनश्यन्ति दद्रुविस्फोटकच्छुकाः
दिवासौरिं स्मरेत्रात्रौ महाकालं यजन पठेत् जन्मर्क्षे च यदा शौरिर् जपेदेतस्सहस्रकं वेदगे वामवेदे वा जपेदर्धसहस्रकं द्वितीये द्वादशे मन्दे तनौ वाचाष्टमेऽपि वा तद्दद्राशौ भवेद्यावत् पठेत्तावद्दिनावधि चतुर्थे दशमे वापि सप्तमे नौ पञ्चमे गोचरे जन्मलग्नेशे दशाश्वन्तर्दशासु च गुरुलाघवाज्ञेनेन पठेदावृत्तिसङ्ख्यया शतमेकं त्रयमुवाथ शतयुग्मं कदाचन आपदस्तस्य नश्यन्ति पापानि च जयं भवेत् महाकाललये पीठे यत्तवास्जलसन्निधौ पुण्यक्षेत्रे त्वमूले तैलकुम्भाग्रतो गृहे नियमेनेक्तभोक्तेन ब्रह्मचर्येण मौनिना श्रोतव्यं पठितव्यं च साधकानां सुखावहं परं स्वस्त्ययनं पुण्यं स्तोत्रं मृत्युञ्जयाभिधां कालक्रमेण कथितं न्यासक्रमसमन्वितं प्रातः काले शुचिर्भूत्वा पूजायां च निशामुखे पठतां नैव दुष्टेभ्यो व्याघ्रसर्पादितो भयं नाग्नितो न जलाद्वायोर्देशे देशान्तरेऽथवा नाकाले मरणं तेषां नापमृत्यो भयं भवेत् आयुर्वर्षशतं साग्रं भवन्ति चिरजीविनः नातः परतरं स्तोत्रं शनितुष्टिकरं महत् शान्तिकं शीघ्रफलदं स्तोत्रमेतन्मयोदितं तस्मात् सर्वप्रयत्नेन यदिच्छेदात्मानो हतं कथनीयं महादेवी नैवा भक्तस्य कश्चित्। श्री शनि वज्र पंजर कवच श्री गणेशाय नमः। विनियोगः ओम अस्य श्री शनैश्चर वज्र पंजर कवचस्य कश्यप ऋषिः अनुष्टुप छन्दः श्री शनैश्चरो देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः ऋष्यादिन्यासः श्री कश्यप ऋषये नमः शिरसि अनुष्टुप छन्दसे नमः मुखे श्री शनैश्चर देवतायै नमः हृदि श्री शनैश्चर प्रीत्यर्थे जपे विनियोगाय नमः सर्वांगे। ध्यान नीलांबरो नीलवपुः किरीटी गृध्रस्थितस्त्रास्त्रकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु सितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा
द्वादशाष्टम जन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितां दोषान् सर्वान्नाशयते प्रभुः। स्वधा स्तोत्रम् ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नागे भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधोत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः लभेच्छाद्दशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधोत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत् साध्वीं पुत्रं गुणान्वितं। पितॄणां प्राणतुल्या त्वं द्विजविजीवनरूपिणी श्राद्धाधिष्ठात्री देवी च श्राद्धादीनां फलप्रदा। बहिर्मनसो गच्छ पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहिणां वृद्धिहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सुब्रते आविर्भावस्थिरो भावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा। निरूपिताश्चतुर्वेदे षट्प्रशस्ताश्च कर्मिणां पुरासीत् त्वं स्वधा गोपी गोलोके राधिका सखी। धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता। ध्वस्ता त्वं राधिका शापाद् गोलोकाद्विश्वमागता। कृष्णाश्लिष्टा तया दृष्टा पुरा वृन्दावने वने। कृष्णालिङ्गन पुण्येन भूता मे मानसी सुता। अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रिया। स्वाहा सा सुन्दरी गोपी पुरासीद् राधिका सखी। रतौ स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता। कृष्णेन सार्धं सुचिरं वसन्ते रासमण्डले। प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधया पुरा। तस्याः शापेन सा ध्वस्ता गोलोकाद्विश्वमागता। कृष्णालिङ्गपुण्येन समभूद्वहनिकामिनी। पवित्ररूपा परमा देवाद्यैर्वन्दिता नृभिः। यन्नामोच्चारणेनैव नरो मुच्येत पातकात्। या सुशीलाभिधा गोपी पुरासीद्राधिका सखी। उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः। प्रध्वस्ता सा च तच्छापाद् गोलोकाद्विश्वमागता। कृष्णालिङ्गपुण्येन सा बभूव च दक्षिणा। सा प्रेयसितरौ दक्ष्या प्रशस्ता सर्वकर्मसु। उवास दक्षिणे भरतर दक्षिणा तेन कीर्तिता। गोप्यो बभूवस्तिस्रो वैस्वधा स्वाहा च दक्षिणा। कर्मिणां कर्मपूर्णार्थं पुरा चैवेश्वरेच्छया। इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके च संसदि। तस्थौ स सहसा सद्यः स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां। तां सम्प्राप्यस्ते स पितरश्च प्रहर्षिताः। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। पितृस्तोत्रम् जाबालिरुवाच गुरून् वद महाभाग वेदव्यास जगद्गुरो। गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठ भ्राता पितामहः। श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा। पितुः स्वसा जनन्याश्च स्वसा गुरुजनः स्मृताः। पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः। एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः। पिता यस्य क्वचिद्दृष्टो न तस्य कस्यचिद् गतिः। जपो दानं तपो होमः
स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित् करोति सर्वदेवेषां पितरं चानुतप्ययः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिविफलं तत्र दग्धशित्युक्तजीववत् पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि तत्सुतः तेनाननुमतोऽप्येयं कुर्वन्नेवावसीदति यतनात्तु पितरं यस्तु कियत् पुण्यं च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोत्यसंशयम् शृणु वक्ष्ये पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपदमोद्भवो येन तुष्टाव पितरं सतं ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदा परादक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नान तपोहोम जपादीयस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधस्ततेस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं नानापकर्म कृत्वापि यः स्तौति पितरं सुतः सद्ध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति।